षष्ठ्यधिकशततमं सोपानं प्रति स्वागतम्। अहमस्मि देवनारायणः। भवन्तम् अभिवादये। प्रधानवार्ताः। ज्ञानमाधुर्येण सह प्रवेशोत्सवः। उन्मेषभरिताः राज्यस्य विद्यालयाः। प्रथमकक्षा प्रति लक्षशः शिशवः। शान्तिः दूरे। इरान् युद्धं मासत्रयम् अतीतम्। एबोला वैराणु व्याप्तिः अतीव तीव्रा इति विश्व स्वास्थ्य संघटना। SIR व्यवस्थानुसारम् इति सर्वोच्च न्यायालयः। भारते मोदी वर्ये च स्निह्यामि इति ट्रम्पः। वार्ताः विस्तरेण। ज्ञानमाधुर्येण सह प्रवेशोत्सवः। उन्मेषभरिताः राज्यस्य विद्यालयाः। प्रथमकक्षां प्रति लक्षशः शिशवः। ग्रीष्मोपकाशस्य दीर्घविरामात् परं केरलराज्यस्य विद्यालयेषु ह्यः नूतन अध्ययनवर्षस्य उत्साहपूर्णः प्रारम्भः अभवत्। वर्षबिन्दुभिः वर्णाभचत्रैः सह लक्षशः छात्राः ह्यः विद्यालयं प्रविष्टवन्तः। प्रथमवारं पदन्यासं कृतवन्तः शिशवः मधुरपक्वान्नैः वाद्यगोलकैः च अध्यापकैः ज्येष्ठछात्रैः च सामोदं स्वागतीकृताः। तिरुवनन्तपुरस्थ शासकीय आदर्श उच्चतर विद्यालये आयोजितं राज्यस्तरीय प्रवेशोत्सवं मुख्यमंत्री VD सतीशन् महोदयः उद्घाटितवान्। Partnership between government, regulators and financial institutions in advancing the developmental aspirations of our state. At the outset, I congratulate the entire banking fraternity in Kerala for the सार्वजनिक शिक्षा विभागस्य मन्त्री N. शംസുദ്ദീൻ മഹോദയः കാര്യക്രമേ അധ്യക്ഷപദം അലങ്കൃതവാൻ। വലിയ വിജയങ്ങളുടെയും പുതുയുഗത്തിന്റെ തുടക്കം ആകട്ടെ എന്ന് ഞാൻ ആശംസിക്കുന്നു। ഇതരേ മന്ത്രിണः जनप्रतिनिधयश्च विभिन्नजनपदेषु प्रवृत्तानां प्रवेशोत्सवानां नेतृत्वम् ऊढवन्तः। शान्तिः दूरे। इरान् युद्धं मासत्रयम् अतीतम्। इरान् युद्धस्य आरम्भात् इदानीं मासत्रयम् अतीतम्। यद्यपि शान्तिस्थापन चर्चाः सक्रियाः प्रचलन्ति, तथापि युद्धस्य स्थगनं कर्तुं पक्षद्वयमपि सज्जं नास्ति। होर्मुस् समुद्रसङ्कोचस्य नियन्त्रणविषये, इरानस्य परमाणुपरियोजनानां स्थगनविषये च अमेरिका इरान् देशौ अद्यापि दृढं शक्त्यपूर्णं च दृष्टिकोणं धारयन्तौ स्तः। युद्धस्य मासत्रयान्ते एतत् आगोलार्थिक व्यवस्थां गम्भीररूपेण बाधितुम् आरब्धमस्ति। विश्वस्य प्रमुख तैलवाहन मार्गस्य पिधानाम् अन्ताराष्ट्रिय विपण्याम् इन्धनमूल्यस्य तीव्रवृद्धेः कारणम् अभवत्। वितरण शृङ्खलायाः बाधया विविध देशेषु आवश्यकवस्तूनां मूल्यवृद्धिः अपि तीव्रा सञ्जाता। युद्धस्य दीर्घानुवर्तनं वैश्विकार्थिक मन्दतायै कारणं भवेत् इति आशङ्कायां सन्ति विश्वराष्ट्राणि। एबोला वैराणु व्याप्तिः अतीव तीव्रा इति विश्व स्वास्थ्य संघटना। एबोला वैराणु व्याप्तिः अतीव तीव्रां गतिं प्राप्नोति इति विश्व स्वास्थ्य संघटनेन निगदितम्। डेमोक्रेटिक रिपब्लिक ऑफ कोंगो, उगाण्डा देशयोः च एतावत् पर्यन्तं 20,200 जनाः अनेन व्याधिना मृताः। एबोला रोगलक्षणानाम् अन्वेषणे जातः विलम्बः एव अस्य वैराणोः तीव्रव्यापनस्य मुख्यकारणम् अभवत्। तेन सह कोंगो देशेन सह सीमां संलग्नेषु अन्येषु देशेषु अपि अस्य रोगस्य तीव्रसङ्कटसाध्यता अस्ति इति विश्वस्वास्थ्य संघटनेन पूर्वसूचना दत्ता। SIR व्यवस्थानुसारम् इति सर्वोच्च न्यायालयः। केन्द्र निर्वाचन आयोगेन विधायमानं समग्र मतदायकावली परिष्करणं नीतिन्याय व्यवस्थानुसारम् इति सर्वोच्च न्यायालयस्य नीतिपीठेन विहितम्। बिहारे आरभ्य विभिन्न राज्येषु क्रियमाणायाः SIR प्रक्रियायाः नियमसाधुतां परिपृच्छमानाः अभियाचिकाः परिशोधितवता नीतिपीठेन प्रक्रियायां निर्वाचनयोगस्य अधिकारम् अनुकूलितम्। SIR इत्यस्य संविधानसाधुता अपि नीतिपीठेन अङ्गीकृता। भारते मोदी वर्ये च स्निह्यामि इति ट्रम्पः। भारते प्रधानमन्त्रिणो नरेन्द्रमोदिनौ च स्निह्यतीति US राष्ट्रपतिः डोनाल्ड ट्रम्पः प्रस्तुतवान्। US राष्ट्रस्य 65,200तम स्वातन्त्र्यवार्षिकस्य अंशतया नवदिल्लीस्थे भारतस्थानपतिकार्यालये आयोजिते उत्सवकार्यक्रमे ऑनलाइन द्वारा भाषमाणः आसीत् ट्रम्पः। मोदी महान् स्वस्य प्रियसखा इति च तेन भणितम्।
भारतस्य विदेशकार्यमन्त्री एस जयशङ्करः कार्यक्रमे भागं कृतवान्। AR रहमानस्य नेतृत्वे सङ्गीतसत्कारश्च कार्यक्रमस्य अंशतया सम्पन्नः। सम्प्रति वार्तायाः 23-100तमं सोपानम् अत्र सम्पूर्णतामेति। सर्वेभ्यः छात्रसुहृद्भ्यः शोभनं विद्यालयसंवत्सरम् आशंसामहे। अधिकवार्तायै अस्माकं जालपुटं सन्दृश्यताम्। पुटसङ्केतः www.sampritivarta.in। शुभं भूयात्। Thank you.